काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः काश्यश्च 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 परमेश्वासः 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 काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी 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 महारथः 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 शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी च महारथः काश्यश्च परमेश्वासः शिखण्डी च महारथः काश्यश्च परमेश्वासः शिखण्डी च महारथः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो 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 विराटश्च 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 धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः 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 सात्य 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 किश्चापराजितः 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 सात्यकिश्चापराजितः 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 धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः।